श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 39 सर्गः। मेघनादेन इन्द्रग्रहणं। ततस्तमसि सञ्जाते सर्वे ते देवराक्षसाः अयुध्यन्तबलोन्मत्ताः सूदयन्तः परस्परम्। ततस्तु देवसैन्येन राक्षसानां बृहद्बलम् दशांशं स्थापितं युद्धे शेषं नीतं यमक्षयम्। तस्मिंस्तु तामसे युद्धे सर्वे ते देवराक्षसाः अन्योन्यं नाभ्यजानन्त युध्यमानाः परस्परम्। इन्द्रश्च रावणश्चैव रावणिश्च महाबलः तस्मिंस्तमोजालवृते मोहमीयुर्नते त्रयः। स तु दृष्ट्वा बलं सर्वं निहतं रावणो क्षणात् क्रोधम् अभ्यागमत् तीव्रं महानादं च मुक्तवान्। क्रोधात् सूतं च दुर्धर्षः स्यन्दनस्थमुवाचः परसैन्यस्य मध्येन यावदन्तो नयस्व माम्। अद्यैतां स्त्रिदशान् सर्वान् विक्रमैः समरे स्वयं नानाशस्त्रैर्महाघोरैः नयामि यमसादनम्। अहमिन्द्रं वधिष्यामि धनदं वरुणं यमं त्रिदशान् विनिहत्याथ स्वयं स्थास्याम्यथोपरि। विषादो न च कर्तव्यः शीघ्रं वाहय मे रथं द्विः खलु त्वां ब्रवीम्यद्य यावदन्तो नयस्व माम्। अयं स नन्दनोद्देशः यत्र वर्तामहे वयं नय मामद्य तत्र त्वम् उदयो यत्र पर्वतः। तस्य तद्वचनं श्रुत्वा तुरगान् स मनोजवान् आदिदेशाथ शत्रूणां मध्ये नैव च सारथिः। तस्य तं निश्चयं ज्ञात्वा शक्रो देवेश्वरस्तदा रथस्थः समरस्थांस्तान् देवान् वाक्यमथाब्रवीत्। सुराः शृणुत मद्वाक्यं यत्तावन्मम रोचते जीवन्नेव दशग्रीवः साधु रक्षो निगृह्यताम्। येष यतिबलः सैन्ये रथेन पवनौजसा गमिष्यति प्रवृद्धोर्मिः समुद्र इव पर्वणि। न ह्येष हन्तुं शक्योऽद्य वरदानात् सुनिर्भयः तद्ग्रहीष्यामहे रक्षः यत्ता भवत संयुगे। यथा बलौ निरुद्धे च त्रैलोक्यं भुज्यते मया एवमेतस्य पापस्य निरोधो मम रोचते।
ततोऽन्यं देशमास्थाय शक्रः सन्त्यज्य रावणम् अयुध्यत महाराजा राक्षसान् त्रासयन् रणे। उत्तरेण दशग्रीवः प्रविवेशानिवर्तकः दक्षिणेन तु पार्श्वेन प्रविवेश शतक्रतुः। ततः स योजनशतं प्रविष्टो राक्षसाधिपः देवतानां बलं सर्वं शरवर्षैरवाकिरत्। ततः शक्रो निरीक्ष्याथ प्रणष्टं तु स्वकं बलं न्यवर्तयदसम्भ्रान्तः समावृत्य दशाननम्। एतस्मिन्नन्तरे नादः मुक्तो दानवराक्षसैः हा हताः स्म इति ग्रस्तं दृष्ट्वा शक्रेण रावणम्। ततो रथं समास्थाय रावणिः क्रोधमूर्च्छितः तत्सैन्यम् अतिसंक्रुद्धः प्रविवेश सुदारुणम्। तां प्रविश्य महामायां प्राप्तां गोपतिना पुरा प्रविवेश सुसंरब्धः तत्सैन्यं समभिद्रवत्। स सर्वा देवतास्त्यक्त्वा शक्रमेवाभ्यधावत महेन्द्रश्च महातेजाः नापश्यच्च सुतं रिपोः। विमुक्तकवचस्तत्र वध्यमानो हि रावणिः त्रिदशैः सुमहावीरैः न चकार च किञ्चन। समातलिं समायान्तं ताडयित्वा शरोत्तमैः महेन्द्रं बाणवर्षेण भूय एवाभ्यवाकिरत्। ततस्त्यक्त्वा रथं शक्रः विससर्ज च सारथिम् ऐरावतं समारुह्य मृगयामास रावणिम्। स तत्र मायाबलवान् अदृश्योऽथान्तरिक्षगः इन्द्रं माया परिक्षिप्तं कृत्वा सप्राद्रवच्छरैः। स तं यदा परिश्रान्तम् इन्द्रं जज्ञेथ रावणिः तदैनं मायया बद्ध्वा स्वसैन्यमभितोऽनयत्। तं तु दृष्ट्वा बलात् तेन नीयमानं महारणात् महेन्द्रम् अमराः सर्वे किन्नु स्यादित्यचिन्तयन्। दृश्यते न स मायावी शक्रजित् समितिञ्जयः विद्यावानपि येनेन्द्रः मायया नीयते बलात्। एतस्मिन्नन्तरे क्रुद्धाः सर्वे सुरगणास्तदा रावणं विमुखीकृत्य शरवर्षैरवाकिरन्। रावणस्तु समासाद्य आदित्यांश्च वसूंस्तथा न शशाक ससङ्ग्रामे योद्धुं शत्रुभिरर्दितः। सतं दृष्ट्वा परिम्लानं प्रहारैर्जर्जरीकृतं
रावणिः पितरं युद्धे दर्शनस्थोऽब्रवीदिदम् आगच्छ तात गच्छामः रणकर्म निवर्तताम् जितं नो विदितं तेस्तु स्वस्थो भवगतज्वरः अयं हि सुरसैन्यस्य त्रैलोक्यस्य च यः प्रभुः स गृहीतो दैवबलात् भग्नदर्पाः सुराः कृताः यथेष्टं भुङ्क्ष्वलोकां स्त्रीन् निगृह्यारातिमोजसा वृथा किं ते श्रमेणेह युद्धम् अद्य तु निष्फलम् ततस्ते दैवतगणाः निवृत्तारणकर्मणः तच्छ्रुत्वा रावणेर्वाक्यं स्वस्थचेता बभूवः अथ रणविगतज्वरः प्रभुः विजयमवाप्य निशाचरेन्द्रः स्वभवनमभितो जगामहृष्टः स्वसुतमवाप्य च वाक्यमब्रवीत् अतिबलसदृशैः पराक्रमैस्तैः मम कुलमानविवर्धनं कृतं यदयमतुल्यबलस्त्वयाद्य वै त्रिदशपतिस्त्रिदशाश्च निर्जिताः नयरथमधिरोप्य वासवं नगरमितो व्रजसेनया वृतस्त्वम् अहमपि तव गच्छतो द्रुतं सह सचिवैरनुयामि पृष्ठतः अथ स बलवृतः स वाहनः त्रिदशपतिं परिगृह्य रावणिः स्वभवनमभिगम्य वीर्यवान् कृतसमरान् विससर्ज राक्षसान् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 29 सर्गः।